अथ षष्ठोऽध्यायः। गोकर्णे महाबलेश्वरलिङ्गोद्भवः। श्रीगणेशाय नमः। श्रीदत्तात्रेयाय नमः। स नामधारकोऽपृच्छदज्ञानध्वान्त भास्कर आदितो गुरुपीठं मे श्रावितं सिद्धसद्गुरो त्रिमूर्तिरवतीर्यात्र कुतः पर्यटतीक्षितौ विशेषतः किमर्थं स गोकर्णं श्रीपदो गतः तीर्थानि बहु सन्तीह तानि हित्वा महीतले श्रीपादश्रीवल्लभोऽसौ गोकर्णे स्थात् कुतो वद इति शिष्यवचः श्रुत्वा सन्तुष्टः सिद्ध आहतम् समीचीनः कृतः प्रश्नः सन्तुष्टोऽस्मि तवोपरि नामधारक ऊचे त्वं तुष्टोऽसि यदि मे वद विस्तरेण गुरोर्लीलां स्वामिन्निति पदे ग्रहीत श्रुत्वा तत्प्रार्थनां सिद्धः सन्तोषेण तमब्रवीत् श्रीगुरोश्चरितं रम्यं नामधारकमे शृणु श्रीगुरोश्चरितं वक्तुं हर्षो मेऽतीव वर्धते लाभो ममाप्यभूद्यस्मात् तल्लीला स्फूर्तिरुद्यत तीर्थानि पर्यटत्येष त्रिमूर्त्यात्मापि सन् स्वयं तस्थौ गोकर्णके क्षेत्रे किमर्थमिति चेत् शृणु दत्तात्रेयः स्वयं तीर्थरूपोऽपि भुवि पर्यटन् निजपर्यटनेनैव भक्तानुद्धरतीश्वरः उपदेक्ष्यन् विशेषेण स्वस्वशङ्कररूपिणः गोकर्णाख्यं ययौ क्षेत्रं प्रसिद्धं यन्महीतले शृणु गोकर्णमाहात्म्यं लोके निरुपमं खलु सावधानमना भूत्वा शृणु त्वं नामधारक अस्मिन् गोकर्णके क्षेत्रे बहवो लेभिरे वरान् अपूर्वमिव तत्क्षेत्रं यत्र साक्षात् सदाशिवः महाबलेशलिङ्गं तत् स्वयंभू शिव एव हि लम्बोदरेण श्रीविष्णोराज्ञयैव प्रतिष्ठितम् इति श्रुत्वा पुनः सिद्धं पप्रच्छ स कुतो वद विघ्नेश्वरेण तल्लिङ्गं स्थापितं विष्णुनुज्ञया सिद्ध आह शृणुष्वार्य कथयामि तवादितः महाबलेश्वरस्येदं चरितं सर्वकामदं कैकसी नामिका भार्या पौलस्त्यब्राह्मणस्य तु अतिभक्त्या सर्वकालं शिवपूजनतत्परा नान्नं गृह्णाति सा नित्यं शिवलिङ्गार्चनं विना एवं सत्याः कदाचित्तु न लब्धं लिङ्गमर्चितुं व्रतभङ्गभिया सा तु मृन्मयं लिङ्गमुत्तमं विधायानर्च परया भक्त्या चैकाग्र्य आस्थिता तदा तत्तनयस्तत्र
रावणो लोकरावणः मातरं द्रष्टुमापन्नो योतिक्रूरो दशाननः प्रणम्य मातरं दृष्ट्वा लिङ्गपूजनतत्परां पप्रच्छ किमिदं भद्रे करिष्यसि वदाखिलम् माता त्वं मम विख्याता दास्यो मे सिद्धयोऽखिलाः किमर्थं मृन्मयं लिङ्गमेतद्दौर्भाग्यमेव मे अस्तु नाम तथाप्यस्य पूजनात् किं फलं मिलेत् सा प्राह पूजनादस्य कैलासपदमाप्यते रावणः प्राह सायासो व्यर्थोऽयं क्रियते त्वया अहमानीय कैलासं दास्यामि क्षणमात्रतः लङ्कापुरेऽपि कैलासमुमारमणसंयुतम् आनीय तुभ्यं दास्यामि त्वरितं न मृषावचः सावधानेन मनसा ततस्तं पूजयानिशम् किं मृन्मयेन लिङ्गेनेत्युक्त्वा यातो निशाचरः मनोवेगेन कैलासं प्राप्य राजतपर्वतम् उत्पाटयितुमारेभे धृत्वा 20 बाहुभिः चालयामास कैलासं रावणः स महाबलः शिरांसि 10 चाप्यस्य प्रान्ते संस्थाप्य यत्नतः उत्सङ्गयोः करान् धृत्वा लीलयैवोज्जहारतम् पातालानि तदा चेलुरपि 7 ततः क्षणात् शेषोऽपि चकितो जातः कूर्मो कस्माच्च शङ्कितः भीता देवगणाः सर्वे चचालाप्यमरावती सप्तोर्ध्वलोकयुक्ता भूः सशैलवनकानना मेरुश्चचाललोकाश्च मेनिरे प्रलयागमम् कैलासीर्याः शिवगणा अभवन् भयपीडिताः भीतभीताद्रिदुहिता शङ्करं शरणं गता शिवालिङ्ग्य शिवं प्राह कैलासोऽयं पतत्यधः अकस्मात् किमिदं प्राप्तं सभागेहादिकम्पितम् आक्रान्तः सर्वतो जातो भवतः स्वस्थता कुतः कुरुष्वास्य प्रतीकारमित्युक्त्वा तत्पदे ग्रहीत् शङ्करः प्राह गिरिजे भक्तोऽयं रावणो मम क्रीडतीह त्वया चिन्ता न कर्तव्याधुना बले इति श्रुत्वेष वचनं गिरिजा पुनरब्रवीत् शूलपाणे सुरगणान् रक्ष रक्षाखिलान् प्रभो पार्वत्या वचनं श्रुत्वा शङ्करः सर्वशङ्करः वामहस्तेन कैलासमधश्चक्रे स रावणं रावणश्चिन्तया युक्तः कैलासाधस्म मुह्यति स्तोष्ये शिव शिव त्राहि शरणागतरक्षण पिनाकपाणे मां त्राहि जगत्पातृशिरोमणे
शरणं त्वां प्रपद्येतः मरणं किं नु दास्यसि शङ्करो भक्तवात्सल्यात् कृपया परयायुतः पर्वताधोगतं तं च मोचयामास रावणं लङ्केश्वरस्ततो मुक्तो भक्त्या तुष्टावशङ्करं सुस्वरं साङ्गरागाढ्यं कोमलं सकलं जगौ रावणस्य च भक्त्या तु प्रसन्नोऽभूत् स ईश्वरः तस्थौ तत्सम्मुखं हृष्टो निजरूपेण शङ्करः त्रिनेत्रः पञ्चवक्त्रः स भूत्वा सन्तुष्टमानसः रावणं प्राह हृष्टोऽस्मि वरं वरय कामितं रावणः प्राह किं प्रार्थ्यं दासी लक्ष्मीर्गृहे मम तथाष्टनिधयः सन्ति दासा इव सदाशिव चतुरास्यो ज्योतिषिकः सदा मे वशवर्तिनः वृन्दारकास्त्रयस्त्रिंशत् कोटिका मम सेवकाः आश्रयाशोऽपि सोऽग्निर्मे वस्त्रक्षालनकर्मणि योजितो न कृतां तोऽपि हन्ति मद्वचनं विना कुम्भकर्णो मम भ्राता शक्रजेता सुतो मम स्थानं मेऽब्धौ सुरागम्यं कामधेनुर्गृहे मम सहस्रकोटिवर्षायुर्मम कोऽन्योऽस्ति मादृशः वेत्सीदं सर्वमीशान कैलासं नेतुमागतः व्रतमस्ति जनन्या मे नित्यं त्वां पूजयिष्यति दातः पूरय भक्तस्य कृपामूर्ते मनोरथम् ईश्वरो रावणं प्राह कैलासेन प्रयोजनं किं किं गानेन ते दास्ये आत्मलिङ्गं सुदुर्लभं सद्यो लिङ्गार्चनेनैव या मानसवासना सा सम्पूर्णतां यायात् प्राणलिङ्गार्चनान्मम रुद्राभिषेकपूर्वं हि त्रिकालं तस्य पूजनं कृत्वा षडक्षरं मन्त्रं जपित्वाष्टोत्तरं शतम् एवं त्रिवर्षपर्यन्तं पूजनात् सर्वकामभाक् भूत्वा त्वं रावण ततो मत्स्वरूपो भविष्यसि यत्सन्निधावदो लिङ्गं तस्य मृत्युभयं कुतः सर्वे दोषाः प्रणश्यन्ति लिङ्गदर्शनमात्रतः न स्थापयक्षितौ लिङ्गं यावल्लङ्कां गमिष्यसि त्रिवर्षपूजनादीशस्त्वं कैलासश्च ते पुरम् इति कर्पूरगौरेण वरो दत्तस्ततः स च साष्टाङ्गं तं प्रणम्याशु लङ्कां गन्तुं समुद्यतः ऋषीश्वरो नारदोऽथ ज्ञात्वेदं तत्क्षणं द्रुतं मत्वा समञ्जसं सर्वं सुरेन्द्रभुवनं ययौ उवाच नारदस्वस्थमुपविष्टोऽसि किं वद इन्द्रामरत्वं त्वल्लक्ष्मी रावणेनाधुना हृता
जातश्चिरायुर्लङ्केशो लब्ध्वा कर्पूरगौरतः प्राणलिङ्गं शिवेनोक्तं मत्तुल्यस्त्वं भविष्यसि त्रिवर्षपूजनात् त्वं हि मत्स्वरूपो भविष्यसि पुरी च तेऽपि कैलासो नापि मृत्युभयं तव इति लब्धवरः शम्भोस्तुष्टो गाद्रावणः पुरम् कारायाम् एसुरा बद्धास्तेषां मुक्तिरतः कुतः लङ्कायां सेव्यतां नित्यं भवद्भिरथ रावणः रम्भोर्वश्यादयो देव्यः सेवां कुर्वन्तु तस्य तु इन्द्रो मुनिमच श्रुत्वा भीतो कम्पतसामरः प्रणम्य नारदं प्राह किं कर्तव्यमितः परम् नारदः प्राह देवेन्द्र ब्रह्माणं शरणं व्रज कथयिष्यत्युपायं ते सज्ञाता सर्वलोकसृट् ततः स मुनिना सार्धं ब्रह्मलोकं द्रुतं गतः तस्मै निवेदयामास यथा वृत्तं सुराधिपः ब्रह्मोवाच सुरेन्द्रं तं वैकुण्ठं गच्छ सत्वरम् दैत्यारिः सह ऋषिकेश उपायं हि विधास्यति ततस्तौ ब्रह्मदेवश्च वैकुण्ठभुवनं गताः प्राप्य नारायणं देवं स्ववृत्तान्तं न्यवेदयन् ब्रह्मोवाच महाविष्णो प्रतीकारं द्रुतं कुरु महासङ्कटमग्रेऽपि तव देव भविष्यति 33,000,000,000 निबद्धा रावणेन हि तन्मोचनार्थमग्रे त्वं क्षितावतरिष्यसि ईश्वरस्य प्राणलिङ्गं गृहीत्वागात्खलाग्रणीः रावणस्य न भङ्गोतः स एवेशो भविष्यति कुरु शीघ्रमुपायं त्वं भविष्यत्यन्यथाग्रतः सुदुस्तरमिदं देव रक्षो निर्दलनं हरे इति ब्रह्मवच श्रुत्वा कोपाध्मातो हरिस्तदा जाता विनष्टिरित्युक्त्वा कैलासं त्वरितो गतः ईश्वरं शङ्करं प्राप्य विष्णुः प्रोवाच रक्ष मे रावणाय कुतो दत्तं प्राणलिङ्गं वदाधुना रावणो राक्षसः क्रूरो देवायद्भृत्यतामिताः कारास्थिताः कतिपयास्तेषां मुक्तिः कथं ततः पयः सर्पा एव वरान् दुराचाराय यच्छसि पश्याधुना मरत्वं स प्राप्तवान् स्वर्गभाग् भवेत् उवाच शिव ईशस्तं विष्णो तद्भक्तिमोहितः विस्मृत्य तुष्टमनसा प्राणलिङ्गं मयार्पितं रावणस्वशिरश्छित्त्वा वीणां कृत्वा स्वयं जगौ सुस्वरं साङ्गरागाढ्यं सामगानं सुमञ्जुलं पार्वती सापि दातव्येत्येवं मोहो ममाभवत् विस्मृत्य रावणायैव
प्राणलिङ्गं मयार्पितं विष्णुरूच उमाकान्तत्वमेवं दुर्लभान् वरान् ददास्येतेन मे कष्टं दुष्टा मत्ता भवन्ति हि अवतारप्रसङ्गो मे घटते तो यतोऽसुराः भवन्ति ते सुदुर्धर्षा देवब्राह्मणपीडकाः लिङ्गं तस्मै कदा दत्तं सोऽद्य गतो नम ईश ऊचे पञ्चनाडी मितकालस्ततो गतः इति श्रुत्वा शिववचः सूर्यादर्शनकारणम् विधाय विष्णुराहूय नारदं प्राब्रवीदिदम् देवर्षे नारदाशु त्वं गच्छ मानसवेगवत् लङ्कां गच्छति दुष्टोऽसौ लिङ्गमादाय रावणः गत्वा तदग्रतस्तस्य गमनाय विलम्बनं कुरु यत्नेन सोऽद्यापि न गतो निजमन्दिरम् सूर्योऽप्यदृश्यतां यायात् सन्ध्यावन्दनकर्मणि तिष्ठेत् स रावणो नूनं विघ्नोऽप्यस्य भविष्यति इत्याज्ञप्तः स हरिणा नारदः सत्वरं ययौ मनोगत्या गतस्तत्र रावणस्य पुरःपथि ततो विष्णुरुवाचेदं स्वगतं गणनायकं विघ्नाय प्रेरयिष्यामि सत्वरं विघ्नहेतवे इत्युक्त्वाथ समाहूय गणेशं विष्णुरब्रवीत् विघ्नेशान गणेशान रावणस्त्वामुपेक्षते त्वां नमन्ति सुरास्तेषां सिद्धिं याता मनोरथाः ये लोके त्वामुपेक्षन्ते तेषां विघ्नाः पदे पदे अद्य त्वामनिवेद्यासौ निधानं रावणो हरत् प्राणलिङ्गं महेशस्य मोहयित्वा प्रयत्नतः अतोऽद्य भवता कार्यं रावणस्य विवञ्चनं बालवेषधरो भूत्वा तं व्याजेन विवञ्चय समार्गे स्तमिते सूर्ये सन्ध्यावन्दनकर्मणि रावणस्थास्यति मुनिः तदर्थं चाग्रतो गतः शिवाज्ञया रावणः कौ लिङ्गं न स्थापयिष्यति करे मूत्रोत्सर्गे च कर्मणि बालभावेन तं गच्छ सौम्यशिष्यात्मनाथवा स यथा येन विश्वासं यायात् प्राज्ञ तथा कुरु सन्ध्याकाले त्वत्करे स लिङ्गं दास्यति निश्चितं गृहीत्वा कौनिधेहि त्वं ध्रुवं स्थास्यति तत्र तत् व्याजेन जय्यः खल इत्युपायं सम्यग्विचार्येति जगादविष्णुः तथेति चोक्त्वा गणनायकोऽपि पाथेयभक्ष्यं स हरिं ययाचे पञ्चखाद्यतिलान् क्षीरं नारिकेलेक्षुदाडिमं मोदकां लड्डुकांश्चैव देहि मे घृतसम्प्लुतान् संमृदूंश्चणकान् लाजान् शर्करासहितान् हितान् स्वामिन्मे भक्षणायाद्य
देहीति तमयाचत विघ्नेश्वरेण यद्यत्तु याचितं भक्ष्यमुत्तमं तत्तत्तस्मै ददौ विष्णुः जक्षन्वर्णीव निर्ययौ ब्रह्मर्षिर्नारदस्त्वग्रे रावणस्य मनोजवः गत्वा तं प्राह विनयादागतोऽसि कुतो वद रावणो नारदं प्राह गत्वा कैलासपर्वतं प्रसादितो मया तत्र चन्द्रमौलिर्वरप्रदः भूत्वा मे सुप्रसन्नः सः आत्मलिङ्गं प्रदत्तवान् सर्वं कामप्रदं रम्यं वरानपि बहून्मुने नारदः प्राह लङ्केश फलितं दैवमेव ते लिङ्गं मृत्युहरं लब्धं जाने तदहमादितः तन्मह्यं दर्शय ततो विलोक्य च परीक्ष्य च कथयिष्यामि ते लिङ्गलक्षणानि सविस्तरम् नारदस्य वचः श्रुत्वा रावणः शङ्कितान्तरः दूरतो दर्शयामास करे वासोपसार्य सः तद्दृष्टा नारदः प्राह लङ्केशमुपवेश्य च लिङ्गस्य महिमानं ते शृणु वक्ष्यामि सादरम् रावणस्य तु लिङ्गस्य जानाम्युत्पत्तिमादितः कथयामि कथामस्य त्वं भवैकाग्रमानसः मृग एकः कदाचित्तु कालाग्निसदृशो वने सैरभप्रभृतीन् वन्यान् भक्षयित्वा चचारः ब्रह्मविष्णुमहेशान मृगयार्थं वनं गताः त्रिमूर्तयो मृगं हत्वा तस्य मेदो भजन् सदा तस्य स्युः त्रीणि शृङ्गाणि लिङ्गानि तदधोऽपि च त्रीणि त्रिभिर्गृहीतानि प्राणलिङ्गानि तानि तु माहात्म्यं शृणुलिङ्गस्य रावणस्यैकचेतसा त्रिवर्षं पूजयेद्यः स ईश्वरो वरदो भवेत् यत्र तिष्ठेदिदं लिङ्गं स कैलासो न संशयः ब्रह्मविष्णुमहेशानां महत्त्वं लिङ्गधारणात् शृण्वन्यमपि वक्ष्यामि महिमानं हि रावण सप्राह न शृणोमीह लङ्कां यास्यामि सत्वरम् इत्युक्त्वा गन्तुमुद्युक्तं रावणं प्राह नारदः सन्ध्यावन्दनकालोऽयं ब्राह्मणानामुपागतः अनेकवेदवेत्ता त्वं कथं मार्गं क्रमिष्यसि सन्ध्याकाले ध्वनिप्राप्ते सन्ध्यालोपो भवेन्न किम् अहं तिष्ठामीह सन्ध्यावन्दनं कर्तुमेव हि इत्युक्त्वा रावणं सिन्धुं सम्प्राप्तो नारदो मुनिः अत्रान्तरे ब्रह्मचारी वेषधारी गणेश्वरः रावणस्याग्रतो भूत्वा यज्ञियाः समिधोच्छिनत् मनसा चिन्तयद्रक्षः सन्देहोऽयमुपागतः व्रतभङ्गो भवेत् सन्ध्या वन्दना भावतो मम क्रियाकाले नैव धार्यं लिङ्गं नापि महीतले स्थापितव्यमतः सन्ध्याकालेऽस्मिन्
किं करोम्यहम् अयं तु ब्रह्मचारीः बालकोऽतीव सुन्दरः सिन्धुतीरं पर्यटति गत्वा पृच्छामि तं खलु ब्रह्मचारी वटुरयं नैव विश्वासघातकृत् तत एतन्महालिङ्गं दत्तैतस्य करेऽत्र तु कुर्वे सन्ध्यावन्दनानि नित्यकर्मेति रावणः विचार्य प्रययौ तस्य समीपं ब्रह्मचारिणः लम्बोदरो दशग्रीवं दृष्ट्वा दूरं ययौ भिया रावणोऽप्यभयं दत्त्वा तत्समीपं समागतः रावणो मञ्जुलं प्राह कस्त्वं माता पिता तव को वा कस्मिन् कुले जन्म तव जातं वदस्व मे उवाच ब्रह्मचारी तं मां पृच्छसि कुतो वद पितृभ्यां तव किं देयं ऋणं ते कथयाग्रतः प्रहसन्नपि लङ्केशः स्नेहभावेन तत्करं प्रगृह्य प्राह पृच्छामि प्रीत्या मां वद पुत्रक ब्रह्मचारी ततः प्राह महात्मास्ति पिता मम रुद्राक्षभूषितो भस्मलिप्तगात्रो जटाधरः तस्य शङ्कर इत्याख्या भिक्षार्थमटति क्षितिं नक्तन्दिवमुमा संज्ञा मम मातापि विश्रुता एतावत् पृच्छसि कुतो बालकोऽहमधीरधीः मुञ्च मुञ्चकरं यास्ये गृहं त्वत्तो बिभेम्यहम् इति श्रुत्वा द्विजसुतं मत्वा तं प्राह रावणः भिक्षुकस्ते पितारङ्कः सुखवार्ता कुतस्तव मम लङ्कापुरी हैमी यत्र रत्नमयानि तु गृहाणि तां समागच्छ तत्र देवार्चको भव यद्यद्याचसि तत्तत्ते दीयते सकलं मया मया सह समागच्छ सुखं स्थास्यसि निर्वृतः सप्राहलङ्कां नो यास्ये नरादायत्र राक्षसाः ते मामारण्यकं बालं भक्षयिष्यन्ति राक्षसाः तस्माल्लङ्कां न यास्यामि करं मुञ्च व्रजाम्यहम् चणकाशनतोषान्ता क्षुन्मे यास्ये ततो गृहम् इत्युक्तवन्तं तं बालं प्रसाद्य प्राह रावणः यावत् सन्ध्यामुपासिष्ये तावल्लिङ्गं गृहाण भोः बालकः प्राह ते लिङ्गं मन्ये गुरुतरं तु तत् करे धर्तुं न शक्नोमि मां पीडय वर्णिनं लिङ्गं जडमहं मूढो धर्तुं शक्नोमि नैव हि करं मुञ्च गृहं यास्ये धर्मोऽनेन भवेत्तव एवं श्रुत्वापि तं प्रार्थ्य तल्लिङ्गं तत्करे ददौ गत्वा समुद्रतीरं स सन्ध्यावन्दनमारभत ब्रह्मचारी तमाभाष्य स्थितः प्रोवाच रावणं यावत् सामर्थ्यमादाय लिङ्गं तिष्ठामि निश्चितं त्वं शीघ्रमेहि नो चेत् त्वां त्रिराहूय प्रयत्नतः
अनागते त्वयिक्षित्यां स्थापयिष्याम्यसंशयम् एवं निर्धार्य हस्ताभ्यां लिङ्गमादाय सस्थितः दिवि देवा विमानेषु स्थिताः कौतुकमीक्षितुम् अर्घ्यप्रदानकाले तं रावणं सगणाधिपः प्राह वोढुं न शक्नोमि लिङ्गं ते शीघ्रमेहि भोः न्यासपूर्वकमर्घ्यं स दास्यन्तिष्ठक्षणं त्वहम् आगमिष्यामीति हस्तमुद्रां तस्मै व्यदर्शयत् पुनः क्षणं विराम्यासौ त्रिराहूय गणेश्वरः प्राह भारं न शक्नोमि वोढुमागच्छ सत्वरम् दशाननो गणेशेन त्रिराहूतोऽपि नागतः स्वस्थान् सुरगणान् कृत्वा साक्षिणो गणनायकः श्रीविष्णुं मनसा स्मृत्वा स्थापयामास भूतले लिङ्गं सन्तोषमापन्ना देवाः पुष्पमुचो दिवि दत्त्वार्घ्याणि स लङ्केशः शीघ्रमागत्य बालकं तल्लिङ्गं स्थापितं दृष्ट्वा क्रुद्धो बालं व्यतर्जयत् विश्वासघातकसुदाम्भिककूटतोकत्वं विप्रलम्भक सुवञ्चकमूर्खरङ्क रे बुद्धिपूर्वकमिदं कृतवानसीति प्रोक्त्वा व्यताडयदसावह सद्रुदित्वा बालकः प्राह यस्मान्मामसमर्थमनागसम् ताडयिष्यसि पित्रेदो वक्ष्यामीति ब्रुवन् गतः ततः स रावणो लिङ्गं करैर्धृत्वा हठेन तु उद्धर्तुं यतमानोऽपि तदुद्धर्तुं शशाकनो स्वशिरस्ताडयामास चकम्पे धरणी तदा रावणस्य बलं क्षीणं जातं लिङ्गं महाबलं महाबलेश्वर इति लिङ्गनाम ततोऽभवत् निष्पीडनेन चोद्धाराद् गोकर्णाकारतां गतम् लङ्कानाथोऽथ तत्रैव तपस्तप्त्वा लभद्वरान् ततः प्रभृति तत्क्षेत्रं जातं गोकर्णसंज्ञितं समस्ता देवतास्तत्र तत आरभ्य संस्थिताः अद्भुतो महिमा तस्य प्रोक्तस्कन्दपुराणके इति सिद्धवचोऽभिलाषुकः स निशम्याप्यथ नामधारकः स्म विपृच्छति तत्प्रवक्ष्यति क्षितिदेवो मतिमान् सरस्वती। स्वस्ति श्रीसिद्धनामधारकसंवादरूपेण सरस्वत्याख्यगङ्गाधरात्मजविरचित नरसिंहसरस्वत्युपाख्यानसंज्ञित महाराष्ट्रभाषान्वित गुरुचरित्रसमानार्थायां वासुदेवानन्दसरस्वतीयतिविरचितायां श्रीगुरुसंहितायां ज्ञानकाण्डे षष्ठः